नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। उपराष्ट्रपतेः जगदीप धनगर महोदयस्य त्यागपत्रस्य पश्चात्तले नूतन उपराष्ट्रपतेः निर्वाचने केन्द्रनिर्वाचनसङ्घः निर्णयं करोति। राज्यसभा लोकसभा प्रतिनिधयः एव उपराष्ट्रपतेः निर्णयं कुर्वन्ति। भाजपा संघः बिहार मुख्यमन्त्रिणः श्री नितीश कुमार महोदयस्य बिहार जेडीयू नेतुः रामनाथ ठाकुर महोदयस्य पूर्व भाजपा अध्यक्षः श्री जेबी नड्डा महोदयस्य केरल भाजपा मुन अध्यक्षः श्री वि मुरलीधर प्रभृतीनां नामानि अपि उपराष्ट्रपति पदाय परिगणयन्ति। छत्तीसगढ़ राज्ये कन्यास्त्रीणां निग्रहणं न्यायीकृत्य मुख्यमंत्री श्री विष्णुदेव साई महोदयः मानवसम्प्रेषणं धर्मपरिवर्तनं च तत्र सः अजायत इति सः प्रास्थौत्। स्त्रीसुरक्षाविषयः अत्यन्तं गुरुतरः एव भवन्ति। बालिकानां धर्मपरिवर्तनश्रमम् अत्यन्तं गौरवरीत्या एव सर्वकारः पश्यति। दशवर्षं यावद् दण्डं लब्धुम् अनेन धर्मपरिवर्तननियमेन शक्यते। धन्यवादः।